अथ गीतामाहात्म्यम्। दरोवाच भगवन् परमेशान भक्तिरव्यभिचारिणे प्रारब्धम् भुज्यमानस्य कथं भवति हे प्रभो। श्रीविष्णुरुवाच प्रारब्धम् भुज्यमानो हि गीताभ्यासरतः सदा समुक्तः स सुखी लोके कर्मणा नोपलिप्यते। महापापादिपापानि गीताध्यानं करोति चेत् क्वचित् स्पर्शं न कुर्वन्ति नളിनीदलमम्बुवत्। गीतायाः पुस्तकं यत्र यत्र पाठः प्रवर्तते तत्र सर्वाणि तीर्थानि प्रयागादीनि तत्र वै। सर्वे देवाश्च ऋषयः योगिनः पन्नगाश्च ये गोपाला गोपिका वापि नारदोद्धवपार्षदैः सहायो जायते शीघ्रम् यत्र गीता प्रवर्तते। यत्र गीता विचारश्च पठनं पाठनं श्रुतम् तत्राहं निश्चितं पृथ्वी निवसामि सदैव हि। गीताश्रयेऽहं तिष्ठामि गीता मे चोत्तमं गृहम्। गीताज्ञानमुपाश्रित्य त्रीन् पालयाम्यहम्। गीता मे परमा विद्या ब्रह्मरूपा न संशयः। अर्धमात्राक्षरा नित्या स्वानिर्वाच्यपदात्मिका चिदानन्देन कृष्णेन प्रोक्ता स्वमुखतोऽर्जुनम्। वेदत्रयी परानन्दा तत्त्वार्थज्ञानसंयुता योऽष्टादशं जपेन्नित्यम् नरो निश्चलमानसः। ज्ञानसिद्धिं स लभते ततो याति परं पदम्। पाठे समर्थः सम्पूर्णे तथोऽर्धं पाठमाचरेत् तदा गोदानजं पुण्यम् लभते नात्र संशयः। त्रिभागं पठमानस्तु गङ्गास्नानफलं लभेत्। षडंशं जपमानस्तु सोमयागफलं लभेत्। एकाध्यायं तु यो नित्यम् पठते भक्तिसंयुतः रुद्रलोकमवाप्नोति गणो भूत्वा वसेच्छिरम्। अध्यायं श्लोकपादं वा नित्यं यः पठते नरः स याति नरतां यावत् मन्वन्तरं वसुन्धरे। गीताया श्लोकदशकम् 7 5 चतुष्टयम् दौत्रीनेकं तदर्धं वा श्लोकानां यः पठेन्नरः चन्द्रलोकमवाप्नोति वर्षाणामयुतं ध्रुवम्। गीतापाठसमायुक्तः मृतो मानुषतां व्रजेत्। गीताभ्यासं पुनः कृत्वा लभते मुक्तिमुत्तमाम्। गीतेत्युच्चारसंयुक्तः म्रियमाणो गतिं लभेत्। गीतार्थश्रवणासक्तः महापापयुतोऽपि वा वैकुण्ठं समवाप्नोति विष्णुना सह मोदते। गीतार्थं ध्यायते नित्यम् कृत्वा कर्माणि भूरिशः जीवन्मुक्तः स विज्ञेयः देहान्ते परमं पदम्। गीतामाश्रित्य बहवः भूभुजो जनकादयः निर्धूतकल्मषा लोके गीतायाताः परं पदम्। गीतायाः पठनं कृत्वा माहात्म्यं नैव यः पठेत् वृथा पाठो भवेत्तस्य श्रम एव ह्युदाहृतः। एतन्माहात्म्यसंयुक्तम् गीताभ्यासं करोति यः स तत्फलमवाप्नोति दुर्लभां गतिमाप्नुयात्। सूत उवाच। माहात्म्यमेतद्गीतायाः मया प्रोक्तम् सनातनम्। गीतान्ते च पठेद्यस्तु यदुक्तम् तत्फलम् लभेत्। गीताशास्त्रमिदम् पुण्यम् यः पठेत् प्रयतः पुमान्। विष्णोः पदमवाप्नोति भयशोकादिवर्जितः। गीताध्ययनशीलस्य प्राणायामपरस्य च नैव सन्ति हि पापानि पूर्वजन्मकृतानि च। मलनिर्मोचनम् पुंसाम् जलस्नानम् दिने दिने सकृद्गीताम्भसि स्नानम् संसारमलनाशनम्। गीता सुगीता कर्तव्या किमन्यैः शास्त्रविस्तरैः। या स्वयम् पद्मनाभस्य मुखपद्माद्विनिःसृता। भारतामृतसर्वस्वम् विष्णोर्वक्ताद्विनिःसृतम्। गीता गङ्गोदकम् पीत्वा पुनर्जन्म न विद्यते। सर्वोपनिषदो गावः दोग्धा गोपालनन्दनः। पार्थो वत्सः सुधीर्भोक्ता दुग्धम् गीतामृतम् महत्। एकम् शास्त्रम् देवकीपुत्रगीतम् एको देवो देवकीपुत्र एव। एको मन्त्रस्तस्य नामानि यानि कर्माप्येतम् तस्य देवस्य सेवा। शौनक उवाच। गीतायाश्चैव माहात्म्यम् यथावत्सूतमेवद। पुराणारायणक्षेत्रे व्यासेन मुनिनोदितम्। सुहुत उवाच। भद्रम् भगवता पृष्टम् यदि गुप्ततमम् परम् शक्यते केन तद्वक्तुम् गीतामाहात्म्यमुत्तमम्। कृष्णो जानाति वै सम्यक् किञ्चित् कुन्तीसुतः फलम्। व्यासो वा व्यासपुत्रो वा याज्ञवल्क्योऽथ मैथिलः। अन्ये श्रवणतः श्रुत्वा लेशम् सङ्कीर्तयन्ति च। तस्मात् किञ्चिद्वदाम्यत्र व्यासस्यास्यान्मया श्रुतम्। संसारसागरम् घोरम् तर्तुमिच्छति यो नरः। गीतानावम् समासाद्य पारम् यातु सुखेन सः। यस्यान्तःकरणम् नित्यम् गीतायाम् रमते सदा। ससाग्निकः सदा जापि क्रियावान् स च पण्डितः। गीतायाः पुस्तकम् यत्र नित्यपाठश्च वर्तते। तत्र सर्वाणि तीर्थानि प्रयागादीनि भूतले। निवसन्ति सदा देहे देहशेषेऽपि सर्वदा। सर्वे देवाश्च ऋषयः योगिनो देहरक्षकाः। श्रीभगवानुवाच। गीता मे हृदयम् पार्थ गीता मे सारमुत्तमम्। गीता मे ज्ञानमत्युग्रम् गीता मे ज्ञानमव्ययम्। गीताश्रयेऽहम् तिष्ठामि गीता मे परमम् गृहम्। गीताज्ञानम् समाश्रित्य त्रिलोकीम् पालयाम्यहम्। गीतानामानि वक्ष्यामि गुह्यानि शृणु पाण्डव। कीर्तनात् सर्वपापानि विलयम् यान्ति तत्क्षणात्। गङ्गा गीता च गायत्री सीता सत्या सरस्वती। ब्रह्मवल्ली ब्रह्मविद्या त्रिसन्ध्या मुक्तिगेहिनी। अर्धमात्रा चिदानन्दा भवग्नी भ्रान्तिनाशिनी। वेदत्रयी परानन्दा तत्त्वार्थज्ञानमञ्जरी। इत्येतानि जपेन्नित्यम् नरो निश्चलमानसः। ज्ञानसिद्धिम् लभेन्नित्यम् तथान्ते परमम् पदम्। पितॄनुद्दिश्य यः श्राद्धे गीतापाठम् करोति हि। सन्तुष्टाः पितरस्तस्य निरयाद्यान्ति स्वर्गतिम्। गीतासुदविशेषोऽस्ति जनेषु चावचेषु च। ज्ञानेऽप्येव समग्रेषु समा ब्रह्मस्वरूपिणी। सर्वशास्त्रमयी गीता सर्वदेवमयो हरिः। सर्वतीर्थमयी गङ्गा सर्ववेदमयो मनुः। गीता गङ्गा च गायत्री गोविन्देति हृदि स्थिते। चतुर्गकारसंयुक्ते पुनर्जन्म न विद्यते। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुश्च सखा त्वमेव, त्वमेव विद्या द्रविणम् त्वमेव, त्वमेव सर्वम् मम देव देव। ॐ तत्सत्।